ఓం గం గణపతియే నమ ఓం నమో భగవతే వాసుదేవాయ భగవద్భక్తులందరికీ ప్రణామాలు మాయి భగవద్గీతను మీరందరూ శ్రద్ధగా విని ఆదరిస్తారని ఆశిస్తున్నాము ఈ భగవద్గీత శ్లోకాలను మీరందరూ భక్తితో శ్రవణం చేసి మమ్మల్ని ఇంకెన్నో వీడియోలు చేయడానికి ఉత్సాహపరుస్తారని ఆశిస్తున్నాము మన సనాతన ధర్మాన్ని మనం కాపాడుదాం మన హిందూ ధర్మాన్ని మన పిల్లలకి భావితరాల వాళ్లకు అందేలా చేద్దాం జై శ్రీకృష్ణ ఓం శ్రీ పరమాత్మనే నమ ఓం శ్రీ పరమాత్మనే నమ అథ తృతీయోధ్యాయ కర్మయోగ అర్జున చేత్ కర్మణస్తే मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव वाक्येन बुद्धिं मोहयसीवमे तदेकं वद निश्चित्य येन श्रीभगवानुवाच लोकेस्विधा पुरा प्रोक्ता मैया नघ ज्ञान योगे नाख्या कर्म योगे नोगिना न ना कर्मण मनारंभाकर्म्यं न चन्यसना देवा सिद्धि सी क्चि क्षणमी जातुतिषत्यकर्म करू कार्यते ह्यवश कर्म सर्व प्रकृतिजैर्गु कर्मेन््रििया संयम्य य मनसास्मरण मन सामरियान्विमूात् मिथ्याचारस्स उच्यते यस्मिन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते नियतं कुरु कर्मत्वं कर्म ज्यायोह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचरः सः यज्ञाः प्रजा सृष्ट्वा पुरो प्रजापतिः अनेन प्रसविष्यध्वम् येषवोऽस्तिष्ठकामधुकु देवान् भावयतानेना ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ इष्टान् भोगान् हि वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघं पापाः ये, ये, ये पचन्त्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञाद्भवति पर्जन्यः यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति ह यः अघायुरिन्द्रियारामः मोघं पार्थस जीवति यस्त्वात्मरि स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृते न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहन्न वर्तेय जातुकर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः उत्सीदे कुत्सीदेयुरिमे लोकाः न कुर्यां कर्म चेदहं सङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः सक्ताः कर्मण्यविद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् न कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः एमे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न श्रूयन्तः मुच्यन्ते तेऽपि कर्मभिः एत्त्वे तदभ्यशूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धिनष्टा न चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयो नवशमागच्छे, तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेया बलादिवनियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विध्येनमिह वैरिणम् धूमेनाव्रियते वह्निः यथा दर्शो मलेन च यतो यथोल्भेनावृते गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोह ज्ञानमावृत्य देहिनम् तस्मात् नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा सं, संस्तभ्यात्मानमात्मना शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः ॐ श्रीपरमात्मने नमः अथ चतुर्थोऽध्यायः ज्ञानयोगः श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह మనోరిష్ కవే బ్రవీత్ జై శ్రీకృష్ణ భగవద్భక్తులందరికీ ప్రణామాలు మా ఈ భగవద్గీతని మీరందరూ ఆదరిస్తారని అనుకుంటున్నాను దీని తర్వాత భగవద్గీత చతుర్థ అధ్యాయం జ్ఞానయోగం గురించి వచ్చే వీడియోలో